श्री परमात्मने नमः। अथ श्री नारायण कवचम न्यासम अंगन्यासः। ओम ओम नमः पादयोः। ओम नम नमः जानुनोः। ओम ओम नमः उर्वोः। ओम नाम नमः उदरे। ओम राम नमः हृदि। ओम यम नमः उर्षि। ओम ळाम नमः मुखे। ओम यम नमः शीर्षि करन्यासः। ओम ओम नमः दक्षिणतर्जन्याम्। ओम नम नमः दक्षिणमध्यमायाम्। ओम ओम नमः दक्षिणनामिकायाम्। महाराज की जय। ओम भम नमः दक्षिणकनिष्ठिकायाम्। ओम गम नमः वामकनिष्ठिकायाम्। ओम वम नमः वामनामिकायाम्। ओम तेम नमः वाममध्यमायाम्। ओम वाम नमः वामतर्जन्याम्। ओम शुम नमः दक्षिणाङ्गुष्ठ ऊर्ध्वपर्वणि। ओम देम नमः दक्षिणाङ्गुष्ठाधः पर्वणि। ओम वाम नमः वामाङ्गुष्ठ ऊर्ध्वपर्वणि। ओम यम नमः वामाङ्गुष्ठाधः पर्वणि। विष्णु क्षरक्षन्यासः। विष्णु षडक्षरन्यासः। ओम ओम नमः हृदये। ओम बिम नमः मूर्धनि। ओम सम नमः भ्रुवोर्मध्ये। ओम ळम नमः शिखायाम्। ओम वीं नमः नेत्रयोः। ओम नमः सर्वसन्धिषु। ओम मह अस्त्राय फटप्राच्यायाम्। ओम मह अस्त्राय फट आग्नेय्याम्। ओम मह अस्त्राय फट दक्षिणस्याम्। ओम मह अस्त्राय फट नैऋत्ये। ओम मह अस्त्राय फट प्रतीच्यायाम्। ओम मह अस्त्राय फट वायव्ये। ओम मह अस्त्राय फट उदीच्यायाम्। ओम मह अस्त्राय फट ईशान्याम्। ओम मह अस्त्राय फट ऊर्ध्वायाम्। ओम मह अस्त्राय फट अधरायाम्। श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण। श्रीहरिः। अथ श्रीनारायण कवचम। राजोवाच यया गुप्तः सहस्राक्षः शिवो सवाहान् रिपुसैनिकान् क्रीडान्यविनिर्जित्य त्रैलोक्याबुभुजे श्रियम् भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथायिनः शत्रून् येन गुप्तो जयन्मर्धे। श्रीशुक उवाच वृत्ताः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुप्रच्छते नारायणाख्यं वर्माहं तदीहैकमनाः शृणु। विश्वरूप उवाच तौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्मा सन्नहरोदभय आगते पादयोर्जानुनोरोर्बोरुदरे हृद्यथोरसि मुखे सरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्ता मङ्गुल्यङ्गुष्ठपर्वशु नसेद्धृदया ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये ळकारं शिखियादिसेत् वेकारं नेत्रयोरिन्द्यान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फलन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिविर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदद्यान्मं सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे धरारिचर्मासि गदेषु चापापासां ददानोष्टगुणोष्टबाहुः जले सुमां रक्षतुमस्य मूर्तिर्यादो गर्भ्यो वरुणस्य पाशात् स्थले सुमायावटुवामनोऽभ्या त्रिविक्रमः केवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिस्तु प्रभुः पायान् नृसिंहो सूर्योतपारे
विमुञ्चतो यस्य महाट्टः संदिशो विनेदुर्नपतंश्च गर्भाः रक्षतु वसो माधुवनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरोवराहः रामोद्रिकूटे स्वतविप्रवासे स लक्ष्मणो व्याधभरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्चः सात् दत्त्वस्त्वयोगादथयोगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारो वतु कामदेवाधयशीर्षा मां पथि देवहेलनाथा देवर्षिवर्यः पुरुषार्चनान्त्रात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्याद्वन्द्वयाद्भयादस्वो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातो धर्मावनो योरुकृतावतारः मां केशवो कदया प्रातरभ्यात् गोविन्दासङ्गममात्तवेणुः नारायणः प्राह्ण उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवो पराह्णे मधुहोग्रदन्भा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रि निशीथ एकोवतु पद्मनाभः श्रीवत्सधामा पररात्रैः सह प्रत्यूष ईशोषधुरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेति भ्रमस्समन्तात् भगवत्प्रयुक्तं दन्दग्दिदन्दग्ध्यरिसन्नमासु कक्षं यथा वात सकोहुतासः गदेशनिस्पर्शनविस्फुलिङ्गे निष्पीड्य कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णचूर्णयारीन् त्वं यातु धान् प्रमथप्रेतमात्रा पिशाचविप्रग्रहघोरदृष्टीन् नरीन्द्रविद्रावै कृष्णपूरितो भूमिस्तनोर्हृदयानि कम्पयन् त्वं तिग्मधारासि विरारिसैन्यामी सप्रयुक्तममि छिन्दि छिन्दि चक्षुंसि चर्मन् शतचन्द्रछादया दिशामघो नाम हरपापचक्षुषां यन्यो भयं गृहेभ्यो भूत्केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्यतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रियः प्रतीपकाः गरुणो भगवान् स्तोत्रस्तो वच्छन्दो मयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्यो हरिर्नामरूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानिन्नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः भातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्तादन्तर्बहिर्भगवान् नरसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं वीयस्यञ्जसा येनादंसितो सुरयूतपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा वदा वा संस्मृतिः साध्या साध्वसात् सा विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हि चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन्दुजः योगधारणया स्वाङ्गं जहौसा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ये चित्ररथः स्त्रीभिर्वृतो यत्र दुजक्षयः गगनान्यपतः सद्यः सविमानो हि यवाक्षिराः सा बाल्यखिल्यवचनादस्थीन्यादाय विस्मितः रास्य प्राची सरस्वत्यां स्नात्पाधां स्वमन्मगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् तां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मर्देश्वरान् ॐ श्रीनारायणार्पणमस्तु सत्याः सन्तु मम कामाः
बोले लक्ष्मी नारायण भगवान की जय।